श्रूयते वा? श्रूयते वा? आं महोदय श्रूयते। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ सप्तमाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। युवोरनाकौ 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 आयनेयिनीयः आयनेयीनीयः आयनेयीनीयः पठखछघां फठखछघां फठखछघां प्रत्ययादीनां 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 झोन्तः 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 अदभ्यस्तात् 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 आत्मनेपदेष्वनतः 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 शीङोरुट् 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 वेत्तेर्विभाषा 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 बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि अतोभिस ऐस् अतोऽभिस ऐस् अतोऽभिस ऐस् बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि नेदमदसोरकोः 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 टाङसिङसामिनात्स्याः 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 ङेर्यः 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 सर्वनाम्नस्मै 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 ञसिञोः स्मात्स्मिनौ ङसिञोः स्मात्स्मिनौ ङसिञोः स्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा पूर्वादिभ्यो नवभ्यो वा पूर्वादिभ्यो नवभ्यो वा जषषि यशस्वी यशस्वी औङ आपः औङ आपः औङ आपः नपुंसकाच्च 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 जषशोषिः जश्शसोषिः जश्शसोषिः अष्टाभ्य औष् अष्टाभ्य औष् अष्टाभ्य औष् षड्भ्यो लुक् षड्भ्यो लुक् षड्भ्यो लुक् स्वमोर्नपुंसकात् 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 अतोम् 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 अतिड्डतरादिभ्यः अदड्डतरादिभ्यः अदड्डतरादिभ्यः तत्र दकारः अपि अर्धमेव अस्ति, अतः अतिड्डतरादिभ्यः अदड्डतरादिभ्यः अदड्डतरादिभ्यः पञ्चभ्यः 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 नेतराच्छन्दसि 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 युष्मदस्मद्भ्यां नसोष् युष्मदस्मद्भ्यां ङसोष् युष्मदस्मद्भ्यां ङसोष्
ङे प्रथमयोरम् ङे प्रथमयोरम् शसो न शसो न भ्यसोभ्यम् भ्यसोभ्यम् पञ्चम्या अत् पञ्चम्या अत् एकवचनस्य च एकवचनस्य च साम आकम् साम आकम् आत औ आत औ नलः तुह्योस्तातम् तुह्योस्तातम् आशिष्यन्यतरस्याम् आशिष्यन्यतरस्याम् विदेशतुर्वसुः विदेशतुर्वसुः समासेनैपूर्वो समासेनैपूर्वे समासेनैपूर्वे त्वोल्यप् क्त्वोल्यप् त्वापिच्छन्दसि क्त्वापिच्छन्दसि सुपां सुलुक् सुपां सुलुक् पूर्वसवर्ण आच्छेयाडा आच्छेयाडा यायाजालः यायाजालः सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः अमोमश् अमोमश लोपस्त आत्मनेपदेषु लोपस्त आत्मनेपदेषु ध्वमोध्वात् ध्वमोध्वात् यजध्वैनमिति च यजध्वैनमिति च तस्य तात् तस्य तात तप्तनप्तनथनाश्च तप्तनप्तनथाश्च तप्तनप्तनथाश्च तप्तनप् तप्तनप् तनथनाश्च तनथनाश्च तप्तनप्तनथनाश्च तप्तनप्तनथनाश्च इदन्तोमसि इदन्तोमसि त्वोयुक् त्वोयक् क्त्वोयक् इष्ट्वीनमिति च इष्ट्वीनमिति च स्नात्व्यादयश्च स्नात्व्यादयश्च आज्यसेरसुक् आज्यसेरसुक् अश्वक्षीरवृषलवणानाम् अश्वक्षीरवृषलवणानाम् आत्मप्रीतौ क्यचि आत्मप्रीतौ क्यचि आमि सर्वनाम्नः सुट् आमि सर्वनाम्नः सुट् त्रेस्त्रयः त्रयस्त्रयः ह्रस्वनद्यापोनुट् ह्रस्वनद्यापोनुट् षट्चतुर्भ्यश्च षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि श्रीग्रामण्योश्छन्दसि गोः पादान्ते गोः पादान्ते
इदितोनुं धातोः इदितोनुं धातोः इदितोनुं धातोः शेमुचादीनां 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 मस्जिनशोर्झलि मश्जिनचोर्झलि मश्जिनचोर्झलि रदिझभोरचि रधिरभोरचि रधिरभोरचि नेट्यलिटिरथेः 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 रभेरशब्लिटोः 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 लभेश्च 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 आङोयि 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 उपात् प्रशंसायाम् उपात् प्रशंसायाम् उपात् प्रशंसायाम् उपसर्गात् खल्घयोः उपसर्गात् खल्घयोः उपसर्गात् खल्घयोः न सुदुर्भ्यां केवलाभ्यां न सुदुर्भ्यां केवलाभ्यां न सुदुर्भ्यां केवलाभ्यां विभाषा चिन्नमुलोः विभाषाचिन्नमुलोः विभाषाचिन्नमुलोः उगिदचाम् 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 सर्वनामस्थाने धातोः सर्वनामस्थाने धातोः सर्वनामस्थाने धातोः युजेरसमासे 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 नपुंसकस्य झलचः नपुंसकस्य झलचः नपुंसकस्य झलचः इकोचि विभक्तौ इकोचि विभक्तौ इकोचि विभक्तौ तृतीयादिषु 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 भाषितपुंस्कम् भाषितपुंस्कं भाषितपुंस्कं पुंवद्गालवस्य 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 अस्ति दधि अस्थिदधि अस्थिदधि सक्थि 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 अक्ष्णामनङ्मुदात्तः अक्ष्णामनुदात्तः अक्ष्णामनुदात्तः अक्ष्णामनङ्मुदात्तः अक्ष्णामनमुदात्तः अक्ष्णामनमुदात्तः पुनः वदामि अस्ति दधि सक्थि अस्थिदधि सक्थि अस्थिदधि सक्थि अक्ष्णामनङ्मुदात्तः अक्ष्णामनमुदात्तः अक्ष्णामनमुदात्तः छन्दस्यपि दृश्यते छन्दस्यपि दृश्यते छन्दस्यपि दृश्यते ईचद्विवचने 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 नाभ्यस्ताच्छतुः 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 वा नपुंसकस्य वा नपुंसकस्य वा नपुंसकस्य आच्छीर्न आच्छीनद्योर्नुम् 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 शप्ष्यनोर्नित्यम् शप्ष्यनोर्नित्यं शप्ष्यनोर्नित्यं सावनडुहः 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 दृक्स्ववस् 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 स्वतवसां छन्दसि स्वतवसां छन्दसि स्वतवसां छन्दसि दिव औत् दिव औत् दिव औत् पथिमथि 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 रुभुक्षामात् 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 पथिमथिरुभुक्षामात्
पथिमथृभृक्षामात् पथिमथृभृक्षामात् इतोत् सर्वनामस्थाने इतोत्सर्वनामस्थाने इतोत्सर्वनामस्थाने थोन्थः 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 भस्यटेर्लोपः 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 पुंसोऽसुं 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 गोतोणित् गोतोर्णित् गोतोर्णित् नलुत्तमो वा नलुत्तमो वा नलुत्तमो वा सख्युरसम्बुद्धौ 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 अनंसौ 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 ऋदुशनस्फुरदंसो ऋदुशनस्फुरुदंसो ऋदुशनस्फुरुदंसो अनेहसाञ्च अनेहसां च अनेहसां च ऋदुशनस्फुरदंसो नेहसाञ्च ऋदुशनस्फुरुदंसो नेहसां च ऋदुशनस्फुरुदंसो नेहसां च त्रिज्वत्क्रोष्टुः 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 स्त्रियाञ्च स्त्रियां च स्त्रियां च विभाषा तृतीयादिष्वचि विभाषा तृतीयादिष्वचि विभाषा तृतीयादिष्वचि चतुरनडुहो चतुरनडुहोः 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 आमुदात्तः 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 अं सम्बुद्धौ अं सम्बुद्धौ अं सम्बुद्धौ ऋत इद्धातोः ऋत इद्धातोः ऋत इद्धातोः उपधायाश्च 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 उदोष्ट्यपूर्वस्य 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 बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि युवोरष्टाभ्यो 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 लोपोरधिशप्स्यनोः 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 उपधायास्त्रीणि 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 इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे सप्तमाध्याये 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 प्रथमः पादः प्रथमः पादः प्रथमः पादः So all of you must have noticed today we are all in Zoom meeting. This is a different kind of a meeting tool in which you can switch on your video. You can yourself I think talk, unmute and talk. So now, based on why we wanted to do this is we wanted everybody to switch on the video so that we will be able to see whether you are able to tell. By seeing your face, I can at least in the panel view, I'll be able to see if you are all able to tell properly, and if you are having some difficulty, I can repeat or do something to teach again. All those things can be done. So this is quite easy for us to interact. So this is one of the things which I think we have changed from this class.
I would request all of you to use the facility. If you are traveling and if there is background noise, please don't switch on the video. So switch on the audio. Especially if there is background noise, please don't disturb the class. That all of you know already. The next thing that we can do is we can also see our other friends. See, so you know who is studying with you. So there are a lot of small children. Sri Vidya, she is our youngest kid who is studying this Ashtadhyayi. So she already by hearted 5 verses and sent me the audio also. Such is her dedication. She has already by hearted many shlokas. The Bhagavad Gita, all the 700 shlokas by Jagat Guru's grace, she has by hearted the Bhagavad Gita shlokas also. We have some 2 children from Austin who have been studying with us for quite a long time. They have completed Bhagavad Gita 5 years back, 5-6 years back. They have done Vishnu Sahasranama, they have done Amarakosha, Prathama Kanda, Ditya Kanda. They are Sri Kriti and Narayana there, who are very, very devoted, dedicated, sincere students. They also do some mischief in between. Narayana will be doing some mischief in between. I wanted to see what mischief he is doing. So now I am having camera now. So I can see the video and I can find out if he is doing some mischief, whether he is really telling or not. I can find out that. Of course, we have all other elder students who have been supporting us, who have been with us for long time. So I just wanted to see the face and associate the name with the face. That was one thing I was missing in the previous classes. Some of them whom I know, whom I have met, I always remember them. As soon as I see the name, I can always remember. But whenever Ramakrishna Shastri Mahodaya, he is a very devoted person. He is also attending regularly. Narayan Swami Mahodaya, I think he is also attending. Muthu Lakshmi Bhagini, of course, she is a scholar. So there are a lot of people who are attending. So if we see the faces, we will all be inspired and motivated that so many people are studying Ashtadhyayi. I will also study. Our Sonia Bhagini is also there. She is also studying. So like this, we are all inspired by seeing each other's faces. That was one change which I thought we should make. I should thank our e-learning team for quickly responding to my request and changing from webinar to meeting. Now, we have some more time. So anybody who is ready, who can read the sutras, we can start practicing. Anybody who has already by hearted can also tell. I will give chance to Sri Vidya after some time. First, I will allow others to tell. Deva Parthasarathi Bhrata, Parthasarathi Bhavan Kutaha. From where are you attending this class? Tamil Nadu, Coimbatore, Mahodaya. Engappa padikira nee? Mahodaya, first school irundom, adukapram we went to Dharma Gurukulam Padani. There I was studying Sanskrit, Ayurveda, Indian mathematics, astronomy, and Idihasas, Purana, Mahabharata, Ramayana, and all. Dharma Gurukulam is Anadi Foundation. Yes, Mahodaya. Excellent. So our friend is from Anadi Foundation's Gurukulam. So you can start reading if you can start reading. Yes, Mahodaya. Mahodaya memorized around 20. Okay. So then you tell 20 sutras. Okay, Mahodaya. Okay, Mahodaya. Yuvoranako ayane yiniya padhaka jagham pratyadinam. Screen pakadani. Pakama sun. Okay, Mahodaya. But the screen is required for others. The screen is required for others. Have to show the screen. Jontaha adabhyastat atmane padeshvanataha shingorut veter vibhasha bahulam chandasi atobhisa ais bahulam chandasi nedamadasorakoh tanga singa saminatsyah
ऐ ङेर्यः ङेर्यः सर्वनाम्नस्मै ञसिञ्योः ङसिञ्योः नसिञ्यो नसि का ख ग घ न नसिञ्योः ङसिङोऽस्मात् स्मिनौ आ, ङसिङोऽस्मात् स्मिनौ पूर्वादिभ्यो पूर्वादि पूर्वा जसषि आ, पूर्वादिभ्यो नवभ्यो नवभ्यो वा जशस्यि झषषि औङ आपः औङ आपः नपुंसकाच्च जशशोः झषसोऽसिः वेरी गुड அடுத்த சூத்திரம் சொல்லிட்டு இருந்தது அஷ்டாப்ய औष अष्टाभ्य औच् ओके धन्यवादाः उत्तमप्रयत्नः सम्यक् उक्तवान् आं महोदय इतोपि सम्यक् वक्तव्यम् अस्तु महोदय अहं प्रयत्नं करोमि इदानीं रामकृष्णशास्त्री महोदयः कृपया वदन्तु आरम्भतः वदन्तु ॐ युवोरनाकौ आयनेयीनीयः फढखच्छघां प्रत्ययादीनां झोऽन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङसिगसामिनात्स्याः टाङसिगसामिनात्स्याः नेर्यः सर्वनाम्नस्मै ङसिञ्योः स्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जससि औङ आपः नपुंसकाच्च जस्यसोऽसिः अष्टाभ्य औष षड्भ्यो लुक् स्वामिनो स्वमोर्नपुंसकात् अतोम् अदृडतरादिभ्यः पञ्चभ्यः अदृडतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यान्यशोष् ने प्रथमयोरम् शशोनभ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातड् तुह्योस्तातड्डशिष्यन्यतरस्याम् इल्लது तुह्योस्तातं नाद् तुह्योस्तात् तुह्योस्तातङ्गशिष्यन्यतरस्याम् तुह्योस्तातं आशिष्यन्यतरस्याम् आशिष्यन्यतरस्याम् तुह्योस्तातङ्गाशिष्यन्यतरस्याम् तुह्योस्तातङ्गाशिष्यन्यतरस्याम् विदेश्यतुर्वसुः समासेनं पूर्वे त्वोल्यप् त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश् स्मृति भगिनी अस्ति वा साई स्मृति वीडियो आन् कृत्वा वक्तुं शक्यते वा वदतु आरम्भतः एव वदतु स्मृति आरम्भं करोतु न श्रूयते किञ्चित् उच्चैः वदतु युगोरनाकौ आयनीयः फठखच्छखां प्रत्ययादीनां
आत्मनेपदेश जोन्तः झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीनो लुट वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस् एस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्याः नेभ्यः सर्वनाम्नस्मै पुनः वदतु टाङ्गसिंहसामिनात्स्याः टाङ्गसिंहसामिनात्याः नेभ्यः सर्वनाम्नस्मै प्रसिंहोऽस्मात्सिनौ पूर्वादिभ्यो नवभ्यो वा जसष्टि औङापः नपुंसकाच्च जष्टसोऽष्टिः अष्टाभ्य औष अष्टाभ्य औष षड्भ्यो लुक स्वमोर्नपुंसकात् अतो अदिड्डतरादिभ्यः अदड्डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि उष्णदस्मभ्यां रसोष प्रथमयोरं शसो न भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औनलः तुह्योस्तातङ्गाशिष्यन्यतरस्याम् विदेशतुर्वसुः समासेन्यपूर्वे गोर्यप त्वापिच्छन्दसि सुपां सुलुपूर्वसवर्णाश् सुपां सुलुपूर्वसवर्णाच्छेयाडाड्याया जालः आम् अमोमश लोपस्त आत्मनेपदेषु त्वमोध्वात् यजद्वैनमिति च तस्य तात तप्तनप्तनत्थनाश्च इदन्तोमसि त्वोयक इष्ट्वीनमिति च स्नात्व्यायादयश्च आज्जसे रसुक प्रीवियस् वन स्नात्व्यादयश्च पुनः वदतु स्नात्व्यादयश्च आज्जसे रसुक अश्वाक्षीरवृषलवणानाम प्रीतौ व्यचि आम् सर्वनाम्नः सुट त्रेस्त्रयः ह्रस्वनद्यापोनुट षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इदितोऽनुघातोः शेमुचादीनां मस्जिनशोर्झलि रथिजभोरचि नेट्यलिटिरथेः धन्यवादाः। इदानीं मुत्तुलक्ष्मी भगिनी अस्ति वा? आम् आचार्य। रथिजभो रचितः भवति वदतु। रथिजभो रचि नेट्यलिटि रथेः रभेरशब्लिटोः लभेश्च आङोयि उपात् प्रशंसायाम् उपसर्गात् खल् घयोः न सुदुर्भ्यां केवलाभ्यां विभाषा चिन्नमुलोः उगिदचां सर्वनामस्थाने धातोः युजेरसमासे नपुंसकस्य झलचः इकोची विभक्तौ
तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थिदधिसक्त्यक्ष्णाम् अनङ्गुदात्तः छन्दस्यपि दृश्यते ईचद्विवचने नाभ्यस्ताच्छतुः वानपुंसकस्य आच्छीनद्योर्नुं शप्शनोर्नित्यं सावनडुहः दिक्स्वतवसां छन्दसि दिव औत् पतिमत्किरुभुक्षाम् आत् इतोत्सर्वनामस्थाने थोन्थः भस्यटेर्लोपः पुंसोऽसुङ् गोतोणित नलुत्तमो वा सख्युरसम्बुद्धौ अनङ्सौ रुदुशनस्फुरुदंसो नेहसाञ्च तृज्वत्क्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरनडुहोराम् उदात्तः अं सम्बुद्धौ ऋत इद्धातोः उपधायाश्च उदोष्ट्यपूर्वस्य बहुलं छन्दसि युजेरष्टाभ्यो युवोरष्टाभ्यो लोपोरधिशप्शनोरुपधायास्त्रीणि उत्तमम्। इति पाणिनीय सूत्रपाठे सप्तमाध्याये प्रथमः पादः। उत्तमं, सम्यक्। इति पाणिनीय सूत्रपाठे सप्तमोऽध्याये प्रथमः पादः। इदानीम् अरुण कुमार तंगवे। नमस्ते महोदय। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। युवोरनाकौ आयनेनीयफाढः खच्चघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः श्रीङ्गोरुट् वेथेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनास्याः ङेद्यः सद्वनां नस्मै ङसिंह्योऽस्मास्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङ्ग आपः नपुंसकाच्च जशोषिः अष्टाभ्य औष् षट्चतुर्भ्यश्च समो नपुंसकात् अतोम् अदृढतरादिभ्यः पञ्चभ्यः नेतरात् छन्दसि युष्मद् अस्मद्भ्यां ङशोस् ङेः प्रथमयोरं सशोन भ्यसोभ्यं पञ्चम्यात् एकवचनस्य च साम आकम् आत औनलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशतुर्वसुः विदेशतुर्वसुः समासे नञ्च पूर्वे क्त्वोल्यप् त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडार्याया जालः अमोमश् लोपस्त आत्मनेपदेशो ध्वमोभात्। धन्यवाद। भारती डी। नमस्कारः महोदय। यू कैन प्रथमतः एव वदतु। So we practice first 40, first 60 today, more of first 60, so that everybody can by heart also. अथ पाणिनीय सूत्रपाठे सप्तमाध्याये प्रथमः पादः। युवोरनाकौ आयनेयीनीयः फढखचघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः श्रीगोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्स्याः ङेर्यः सर्वनाम्नस्मै ङसिंह्योऽस्मास्मिनौ पूर्वादिभ्यो नवभ्यो वा
जसषि औग आपः नपुंसकाच्च जशसोषिः अष्टाभ्य औष षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अद्दडतरादिभ्यः पञ्चेभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यां युष्मदस्मद्भ्यां ङे प्रथमयोरं शसोनाभ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेश्यतुर्वसुः समासेनैपूर्वेक्त्वोऽल्यप् त्वापिच्छन्दसि सुपां सुलक्पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश्यो लोपस्तात्मनेपदेषु ध्वमोध्वा ಧನ್ಯವಾದ. धन्यवादः ಧನ್ಯವಾದ. ಶಾರದಾ ಗೋಪಾಲನ್. हरि ओम महोदय। ಹಾ ನಮಸ್ತೆ ಭಗಿನಿ. युवोरनाकौ आयनेयीनीयः फडकछघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेतेर्विभाषा बहुलं छन्दसि अथोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः नेदमदसोरकोः टाङ्गसिङसामिनात्स्याः ङेर्यः सर्वनाम्नस्मै ङसिञ्योऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसहर्षि औङ आपः नपुंसकाच्च जस्ससोषिः अष्टाभ्य औष षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अदृडतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यो युष्मदस्मद्भ्यां ङसोष् ङे प्रथमयोरं सशोन भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्यस्तातङ्गाशिष्यन्यतरस्यां समासेनैपूर्वे क्त्वो ल्यप् त्वापिच्छन्दसि किञ्चित् उपरि करोतु महोदय। सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः लोपस्त आत्मनेपदेषु ध्वमोध्वात् यजत्वैनमिति च तस्य तात्। ಧನ್ಯವಾದः. धन्यवादः महोदय. ಧನ್ಯವಾದः. गीर्वाणी. नमस्कारः गीर्वाणी अस्ति. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमपादः युवोरनाकौ आयनेयीनीयः फडकचगां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेतेर्विभाषा बहुलं छन्दसि अतोभिसायिस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्स्याः नेर्यः सर्वनाम्नस्मै ञसिञ्योऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जशहषि औङ आपः नपुंसकाच्च जशसोषिः अष्टाभ्य औष् षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अदड्डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यां दशोष ङे प्रथमयोरं शशोन भ्यसोभ्यं पञ्चम्यात् एकवचनस्य च साम आकम् अतौणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेश्यतुर्वसुः समासेनैपूर्वे क्त्वल्यप् त्वापिच्छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश्. पर्याप्तं वा महोदय? लोपस्थ आत्मनेपदे एकम्
अग्रे उक्त्वा लोपस्थ आत्मनेपदेषु धन्यवादः धन्यवादः। इदानीं श्रीकृति नारायण सन्ति वा? Since they are in USA, they must have gone to the school. नमस्कारः महोदय, किञ्चित् क्लेशमस्ति, पाठशाला गन्तुं समयः चलति इदानीम्। अग्रिमकक्षायां आदौ एव गच्छामि। अस्तु महोदय, धन्यवादः। अस्तु, इदानीं श्रीविद्या वदतु। श्रीविद्या। युवोरनाकौ आयनेयिनीयः पठकजघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोऽभिसायिस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनास्याः न्येर्यः सर्वनाम्नस्मै न्यसिंहोऽस्मात् विनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङ्गापः नपुंसकाच्च जसशोषिः अष्टाभ्याौष षड्भ्यो लुक् स्वमोर्नपुंसकात् अतुङोम् अदृढतरादिभ्यः पञ्चभ्यः नेतरात् छन्दसि युष्मदस्मद्भ्यां युष्मदस्मद्भ्यां नसोष ञे प्रथमयोरं शशोनभ्यसोभ्यं पञ्चम्यात् एकवचनस्य च साम आकम् आत औनलः तुष्योस्तातं गाशिष्यत्यतरस्यां विदेश चतुर्वसुः। She hasn't learnt beyond that one. Okay. See, 35 sutras in 3 days she has learned only at the first instance. It is only Bhagavan's kripa. So let us all clap for her. All of us will clap for her. For Sri Vidya, we will clap. Sri Vidya, you have done well. Please continue the good work. Practice. Thank you have you. done well. धन्यवादाः। भवती अतीव समीचीनतया we all should get inspired by Sri Vidya and we all should learn. I am inspired by her. I personally am inspired by her. Dhanyavadaha. So we will we have 6 more minutes. If anybody wants to chant, we can chant. Narayan Swami Mahodaya, do you want to chant 40 sutras? I think I have memorized 1 to 20. Can I try? 1 to 20. Whatever is possible. अथ पाणिनीय सूत्रपाठे सप्तमाध्याये प्रथमपादः युवोरनाकौ आयनेयनीय फटकचगां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेश्वरतः शीङो रुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोऽभिसायिस् बहुलं छन्दसि टाङ्गसिंहसामिनास्याः नेर्यः सर्वनाम्नस्मै नसिंहोऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि नपुंसक औङ आपः नपुंसकाच्च जशसोषिः अष्टाभ्य औष। वेरी गुड। सरिता गर्ग। महोदय, अहं पठामि एव, कण्ठस्थीकरणं न कृतवती।
अस्तु पठतु चिन्ता नास्ति। आम् युवोरनाकौ आयनेयीनीय खडखच छगां प्रत्ययादीनां झोन्तः अभ्यस्तात् आत्मनेपदेष्वनतः बहु शीङ्गोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस् ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्सिङ् सामिनात्स्याः नेर्यः सर्वनामस्मै नसिनयोः स्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जशस्षि औङ् आपः नपुंसकाच्च जशशोषिः अष्टाभ्य औष्। धन्यवादः। धन्यवादः महोदय। हेमावती शङ्कर् 20 सूत्राणि भवती पठितुं शक्नोति वा? From which one? प्रथमतः 20 1 to 20. अथ पाणिनीय सूत्रपाठे सप्तमोऽध्याये प्रथमः पादः युवोरनाकौ आयनेयीनीय फडगच्छघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेतेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्स्याः ङेर्यः सर्वनाम्नस्मै ङसिंह्योऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङापः नपुंसकाच्च जशशोषिः अष्टाभ्य औष्। धन्यवादः। धन्यवादः। अहं पठामि वा? भाग्यलक्ष्मी वा? अनुराधा मेघराज सिंगी। अवश्यं पठतु। सप्तमाध्याये प्रथमः पादः युवोरनाकौ आयनेयीनीयीय फडकजगां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङ्गोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्स्याः ङेर्यः सर्वनाम्नस्मै ङसिंहस्योऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसः षि औङ् आपः नपुंसकाच्च जशसोः षिः अष्टाभ्य औष् षड्भ्यो लुक् स्वमोर्नपुंसकात् क्रतोम् अदडदतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यां गसोंश् नेः प्रथमयोरं शसो न भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत् औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेहे चतुर्वसुः समासेन पूर्वे क्त्वोऽल्यप् त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश् लोपस्तात्मनेपदेषु ध्वमोध्वात् यजध्वैनमिति च तस्य तात तप्तनप्तनथनाश्च इदन्तोमसि त्वो यक् इष्टवीनमिति च स्नात्। धन्यवादः आचार्य। महोदय एकः प्रश्नः अस्ति 40तमसूत्रे एकवारं दर्शयितुं शक्नोति वा? इदानीम् अस्ति वा नास्ति वा? न दर्श्यते न दृश्यते। अस्तु अत्र प्रायः किम् अस्ति the ones that are separated amah
किमपि अस्ति न दृश्यते इदानीम् इदानीं दृश्यते वा? नास्ति महोदय 41 is लोपस्थ आत्मनेपदेषु अहं दृष्ट्वा वदामि एकवारं मम स्क्रीन् मध्ये नास्ति सूत्राणि तत् स्क्रीन् मध्ये नागच्छति इदानीं एकवारम् अहं दृष्ट्वा वदामि एकक्षणं ददातु आं महोदय अमोमश् अत्र तस्य on the side it is given amah mash अमेमश् भवति वा अमोमश् भवति अमो एव वा विसर्गसन्धेः नियमः अस्तु अमो एव अस्तु विनाक्षरसमां नायमतिगम्य महेश्वरात् व्याकरणं प्रोक्तस्मै पाणिनये लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः राम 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 गुरुवासरे पुनः मिलामः सर्वे अभ्यासं कृत्वा आगच्छन्तु धन्यवाद महोदय धन्यवादः धन्यवादः महोदय नमस्कारः महोदय धन्यवादः तथैव धन्यवादाः नमस्काराः सर्वेभ्यः धन्यवाद महोदय महोदय धन्यवादः महोदय महोदय वदतु नमस्कारः बहुलं छन्दसि त्रीणि वारम् आगच्छति कथम् इत्युक्ते तत्र अर्थ काण्टेक्स्ट् सर्वं भिन्नम् अस्ति तत् अस्माभिः अर्थकक्षामध्ये अस्माभिः अध्येतव्यम् अर्थः एकमेव भवति इति ज्ञातवान् the previous sutras have a different context, so from the anuvrittis we have to take the contextual meaning. अस्तु महोदय That is, we will learn it in the meaning class. अस्तु धन्यवादः महोदय explanation for the previous sutra. May I ask something? Not related to meaning. Anything else you can ask. In Sutra 35, in the Samastapada, there were two d, and in the Vigraha Vakya was only one. I couldn't find the Sandhi. Is it a mistake in the Samastapada or? Number what is the Sutra? 35, I remember. I don't have the text in front of me. Tushyo statang ashishyanyatar. That is also a Sandhi niyama. It is a Sandhi rule. It is called Namudagama Sandhi. So one more extra, when the Sandhi happens, extra Nakara comes there. Nakara, yes. Oh, okay. Oh, Namudagana, okay. Thank you. So the split version is on the right side. Yes. Whereas the Sandhi version, the combined Sandhi version is on the left side. Yes, yes. Yeah. Oh, it's Namudagama. Yes. Thank you so much. एकः प्रश्नः पृच्छामि वा सप्तमाध्याये सूत्राणि सर्वाणि किं बोधयन्ति इत्युक्ते प्रथमाध्याये संज्ञासूत्राणि सन्ति खलु महोदय एवं सप्तमाध्याये सूत्राणि किं बोधयन्ति केचन तत्र सुबन्त प्रक्रिया विषये सन्ति अतोपि साइस् इत्यादि विषये केचन सुबन्त प्रक्रिया इदानीं सुबन्त प्रक्रिया इत्युक्ते फ्रॉम राम हाउ डू यू derive रामैः all those set of sutras are there. Some of the sutras are related to subanta prakara.